श्रुतिस्मृति पुराणानाम् आलयम् करुणालयम् नमामि भगवत्पाद शंकरम् लोकशंकरम्। अपार करुणा सिंधुम ज्ञानदम शांत रूपिणम श्री चंद्रशेखर गुरुम प्रणमामि मुदान्वहम्। श्री गुरुभ्यो नमः। हरिः ओम्। दिवस्परि प्रथमम् जज्ञे अग्निरस्मद्वितीयम् परिजातवेदाः तृतीयमप्स्य नृमणा अजस्रमिन्धान एनम् जरते स्वाधीः विद्मादे अग्ने त्रेधा त्रयाणि विद्मादे सत्मविभृतम् पुरुत्रा विद्मादे नाम परमङ्गुहायद्विद्मातमुत्संयत आजगन्थ समुद्रे त्वा नृमणा अप्सन्दर्नृचक्षा ईदे दिवो अग्न ऊधन् तृतीये त्वा रजसितस्थिवागुंसमृजस्य गणो महिषा अहिन्वन् अक्रन्ददग्निस्तनयन्निपद्योः क्षामारेरिहद्वीरुधः समञ्जन् सद्यो जज्ञानो विहि विद्धोऽख्यतारोदसी भानुनाभात्यन्तः उषिक्पावको अरतिः सुमेधामर्तेष्वग्निरमृतो निधायि इयर्तिधो ममरुषम् परिभ्रतुच्छुक्रेण शोचिषाद्यामि नक्षते विश्वस्य केतुर्भुवनस्य गर्भ आरोदसीयप्रणाज्जायमानः वीरुञ्जितत्रिमपि नत्परायञ्जनाय दग्निमयजन्त पञ्च श्रीनामुदारो धरुणारगीनाम् मनीषाणाम् प्रार्पणः सोमगोपाः वसोः सोनुः सहसो अप्सुराजा विभात्यग्रपुषसामिधानः यस्ते अद्य गृणवद्भद्रशोचे भूपम् देव घृतवन्तमग्ने प्रदण्डय प्रतराम् वस्यो अच्छाभिद्युम्नम् देव भक्तैयविष्ठ आरभ्रदसौ श्रवसेष्वग्नमुग्ध भजशस्यमाने प्रियः सूर्ये प्रियो अग्नाभवात्युज्जातेन भिनददुज्जनित्वैः त्वामग्ने यजमाना अनद्यो न विश्वावसो निदधिरे वार्याणि त्वया सह द्रविणमिच्छमाना व्रजङ्गो मन्दमुषिजो विवव्रुहो शानो रुक्म उर्याव्यद्योर्दुर्मर्शमायुश्रिगेरुचानः अग्निरमृतो अभवद्वयो भर्यते नन्द्योर्जनयत्सुरेताः। ओ